पित्तदोष उपक्रम अष्टांग हृदय सूत्रस्थान चैप्टर नंबर 13 पित्तस्य सर्पिषः पानं स्वादुशीतैर्विरेचनं स्वादुतिक्तकषायाणि भोजनानि औषधानि च सुगन्धिशीतहृद्यानां गन्धानाम् उपसेवनं कण्ठे गुणानां हाराणां मणीनां रसाधृतिः कर्पूरचन्दनौषीरैः अनुलेपः क्षणे क्षणे प्रदोषश्चन्द्रमाः सौधं हारिगीतं हिमोनिलः अयन्त्रणसुखं मित्रं पुत्रसन्दिग्धमुग्धवाक् छन्दानुवर्तिनो दाराः प्रियाः शीलविभूषिताः शीताम्बुधारा गर्भाणि गृहाण्युद्यानदीर्घिकाः सुतीर्थयुपलस्वच्छ सलिलाशयसैकते साम्भोजजलतीरान्ते कायमाने द्रुमाकुले सौम्याभावाः पयः सर्पिर्विरेकश्च विशेषतः. If you spread this particular shloka, पित्तस्य सर्पिषः पानं स्वादु शीतैः विरेचनं स्वादु तिक्त कषायाणि भोजनानि औषधानि च सुगन्धि शीत हृद्यानां गन्धानाम् उपसेवनं कण्ठे गुणानां हाराणां मणीनाम् उरसा धृतिः कर्पूर चन्दन उशीरैः अनुलेपः क्षणे क्षणे प्रदोषः चन्द्रमाः सौधं हारिगीतं हिमो अनिलः अयन्त्रणसुखं मित्रं पुत्रः सन्दिग्धमुग्धवाक् छन्दानुवर्तिनो दाराः प्रियाः शीलविभूषिताः शीताम्बु धारा गर्भाणि गृहाणि उद्यानदीर्घिकाः सुतीर्थ विपुल स्वच्छ सलिलाशयसैकते साम्भोज जलतीरान्ते कायमाने द्रुमाकुले सौम्या भावाः पयः सर्पिः विरेकः च विशेषतः.